परस्पर समागमी कथान्ते सुमतिर्वाक्यम् व्याजहार महामुनिम् इमौ कुमारौ भद्रं ते देवतुल्यपराक्रमौ गजसिंहगतिवीरौ शार्दूलवृषभोपमौ पद्मपत्रविशालाक्षौ खड्गतूणी धनुर्धरौ अश्विनाविव रूपेण समुपस्थित यौवनौ यदृच्छयैव गां प्राप्तौ देवलोकादिवामरौ कथं पद्भ्यामिह प्राप्तौ किमर्थं कस्य वा मुने भूषयन्ताविमं देशम् चंद्रसुयाविवांबरम् परस्परस्य सदृशौ प्रमाणेंगितचेष्टितैः किमर्थं च मुनिश्रेष्ठ संप्राप्तौ दुर्गमे पथि वरायुधधरौ वीरौ श्रोतुमिच्छामि तत्त्वतः तस्य तद्वचनं श्रुत्वा यथावृत्तं न्यवेदयत् सिद्धाश्रमनिवासं च राक्षसानां वधं तथा विश्वामित्रवच श्रुत्वा राजा परमहर्षितः अतिथि परमौ प्राप्तौ पुत्रौ दशरथस्य तौ पूजयामास विधिवत् सत्कारार्हौ महाबलौ ततः परमसत्कारम् सुमतेः प्राप्य राघवौ उष्य तत्र निशामेकाम् जग्मतुर्मिथिलां ततः तां दृष्ट्वा मुनयः सर्वे
जनकस्य पुरीं शुभां। साधु साध्विति शंसंतो मिथिलां समपूजयन् मिथिलोपवने शून्यम् आश्रमं दृश्य राघवः पुराणं निर्जनं रम्यम् पप्रच्छ मुनिपुङ्गवम् श्रीमदाश्रम संकाशम् किन्विदं मुनिवर्जितम् ज्ञातुमिच्छामि भगवन् कस्यायं पूर्व आश्रमः तच्छ्रुत्वा राघवेणोक्तम् वाक्यं वाक्यविशारदः प्रत्युवाच महातेजाः विश्वामित्रो महामुनिः हन्तते कथयिष्यामि शृणु तत्त्वेन राघव यस्येदमाश्रमपदम् शब्दं कोपान् महात्मना गौतमस्य नरश्रेष्ठ पूर्वमासीन्महात्मनः आश्रमो दिव्यसंकाशः सुरैः सुपूजितः सचेह तपातिष्ठत् अहल्या सहितः पुरा वर्षपूगाननेकांश्च राजपुत्र महायशः तस्यांतरं विदित्वा तु सहस्राक्षस्य चीपतिः मुनिवेशधरो हल्याम् इदं वचनमब्रवीत् ऋतुकालं प्रतीक्षन्ते नार्तिनः सुसमाहिते संगमं त्वहमिच्छामि त्वया सह सुमध्य मे मुनिवेशं सहस्राक्षं विज्ञाय रघुनन्दन मतिं चकार दुर्मेधाः
देवराज कुतूहलात। अथाब्रवीन्नरश्रेष्ठ कृतार्थास्मि सुरश्रेष्ठ गच्छ शीघ्रमितः प्रभो आत्मानं मां च देवेश सर्वदा रक्ष गौतमात्। इन्द्रस्तु प्रहसन् वाक्यम् अहल्यामिदमब्रवीत् सुश्रोणि परितुष्टोऽस्मि गमिष्यामि यथागतम्। एवं संगम्य तु तया निश्चक्रामोटजाततः स संभ्रमात्वरन् राम शंकितो गौतमं प्रति। गौतमं तं ददर्शाथ प्रविशं तं महामुनिं देवदानव दुर्धर्षं तपोबल समन्वितं। तीर्थोदक परिक्लिन्नं दीप्यमानमिवानलं गृहीत समिधं तत्र सकुशं मुनिपुंगवं। दृष्ट्वा सुरपतिस्त्रस्तो विवर्णवदनो भवत् अथ दृष्ट्वा सहस्राक्षं मुनिवेशधरं मुनिः दुर्वृत्तं वृत्तसंपन्नो रोषाद्वचनमब्रवीत्। मम रूपं समास्थाय कृतवानसि दुर्मते अकर्तव्यमिदं तस्मात् विफलस्त्वं भविष्यसि। गौतमेनैव मुक्तस्य सरोषेण महात्मना पेततुर्वृषणौ भूमौ सहस्राक्षस्य तत्क्षणात्। तथा शप्त्वा स वै शक्रम् अहल्यामपि शप्तवान्
इह वर्ष सहस्राणि बहूनि त्वं निवत्स्यसि वायुभक्षानिराहारा तप्यन्ति भस्मशायिनी अदृश्या सर्वभूतानां आश्रमेऽस्मिन् निवत्स्यसि यदा चैतद्वनं घोरम् रामो दशरथात्मजः आगमिष्यति दुर्धर्षः तदा पूता भविष्यसि तस्यातिथ्येन दुर्वृत्ते लोभमोहविवर्जिता मत्सकाशे मुदा युक्ता स्वं वपुर्धारयिष्यसि एवमुक्त्वा महातेजाः गौतमो दुष्टचारिणीम् इममाश्रममुत्सृज्य सिद्धचारणसेविते हिमवच्छिखरे पुण्ये तपस्तेपे महातपाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीय आदिकाव्ये बालकाण्डे अष्टचत्वारिंशः सर्गः अथ एकोनपञ्चाशः सर्गः अफलस्तु ततश्च